शान्ताद्यो शान्ता पृथिवी शान्तमिदमुर्वन्तरिक्षं शान्ता बुधन्वतीरापः शान्ता नः सन्त्वौषधीः। ॐ शान्तानि पूर्वरूपाणि शान्तं नो अस्तु कृताकृतम् शान्तं भूतं च भव्यं च सर्वमेव शमस्तु नः। ॐ इयं या परमेष्टिनी वाग्देवी ब्रह्म संहिता ययैव सस्रुजे घोरं तयैव शान्तिरस्तु नः। इदं यत्परमेष्टिनं मनोवां ब्रह्म संहितं येनैव सस्रुजे घोरं तेनैव शान्तिरस्तु नः। ॐ इमानि यानि पञ्चेन्द्रियाणि मनः षष्ठानि मे हृदि ब्रह्मणा संहितानि येरेव सस्रुजे घोरं तेरेव शान्तिरस्तु नः। ॐ शं नो मित्रः शं वरुणः शं विष्णुः शं प्रजापतिः शं न इन्द्रो बृहस्पतिः शं नो भवत्पर्यमा। शं वरुणः शं विवस्वाञ्जमन्तकः उत्पादाः पार्थिवन्तरिक्षाः शमुनो दिविचरा ग्रहाः। ॐ शं नो भूमिर्वेप्यमाना शमुल्का निर्हतं जयत् शं गावो लोहितक्षीराः शं भूमिरवतीर्यते। ॐ नक्षत्रमुल्काभिहतं शमस्तु नः शमुनो अविचाराः शमु सन्तु कृत्याः शं नो निकातावल्गाः शमुल्कादेशोपसर्गाः शमुनो भवन्तु। ॐ शं नो ग्रहाश्चान्द्रमसाः शमादित्यज्जराहुना शं नो मृत्युर्धूमकेतुः शं रुद्रास्मिग्म तेजसः। ॐ शं रुद्राः वसवः शमादित्या शमग्नयः शं नो महर्षयो देवाः शं देवाः शं बृहस्पतिः। ॐ ब्रह्म प्रजापतिर्धाता लोका वेदा सप्त ऋषयो अग्नयः तैर्मे कृतं स्वस्तयनमिन्द्रो मे शर्म यच्छतु ब्रह्मा मे शर्म यच्छतु विश्वे मे देवाः शर्म यच्छन्तु सर्वे मे देवाः शर्म यच्छन्तु। ॐ यानि कानिचिच्चान्तानि लोके सप्त ऋषयो विदुः सर्वाणि शं भवन्तु मे शं मे अस्त्वभयं मे अस्तु। ॐ पृथिवी शान्तिरन्तरिक्षगं शान्तिः द्यौ शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतय शान्ति विश्वे मे देवाः शान्तिः सर्वे मे देवाः शान्तिः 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 शान्तिभिः ताभिः शान्तिभिः सर्वशान्तिभिः शमयामोहं यदिह घोरं यदिह क्रूरं यदिह पापं तच्छान्तं तच्छिवं सर्वमेव शमस्तु नः। इदं शान्तये इदं नमः।
अथ सूर्योज्योति